नमस्ते प्रिय प्रेक्षक अत्र कल्याणवर्मणा रचितात् सारावली नाम ज्योतिषग्रन्थात् 19विंशतितम अध्यायात् समुद्धृतः द्वितीयः श्लोकः अहमत्र पठामि। अस्मिन् योगे षड्ग्रहयोगनिरूपणमेव आचार्यः करोति। अत्र षड्ग्रहेषु त्रयः शुभग्रहाः त्रयः पापग्रहाश्च आगच्छन्ति। अत्र शुभग्रहेषु चन्द्रः गुरुः बुधश्च, पापग्रहेषु आदित्यः आदित्यपुत्रः शनिदेवः, पुनः अङ्गारकः कुजश्च आगच्छन्ति। अत्र त्रयः शुभग्रहाः त्रयः पापग्रहाश्च योगेऽस्मिन् अन्तर्भवन्ति। योगेऽस्मिन् जातः नरः कीदृशः भवति इति आचार्यः ससूक्ष्मं विशदीकरोति। आदावेव श्लोकमिमं भवन्तः पठन्तु। दाता चलस्वभावः परकार्यकरो विशुद्धस्वत्वश्च रमते निर्जनदेशे रवीन्दुवक्रज्ञ गुरुरविजैः। अतः परं श्लोकस्य सारांशः वयं चर्चां कुर्मः। योगेऽस्मिन् जातः नरः कीदृशः भवति? सः दाता भवति। दाता इत्यस्य सः दानशीलः भवति इत्यर्थः। स्वस्य धनम् अन्यैः प्रदातुं सः दृढनिश्चयः भवति। अतः एव दाता इति पदेन अत्र आचार्यः अर्थं स्पष्टीकरोति। दानशीलः भवति सः नरः इत्यर्थः। पुनः सः कीदृशः भवति? सः चलस्वभावः भवति। चलं स्वभावं यस्य सः चलस्वभावः, सः चञ्चलस्वभावयुक्तः भवति, सः चलचित्तः भवति इत्यर्थः। चलचित्तः भवति। पुनः सः विशुद्धस्वत्वः भवति। विशुद्धं स्वत्वं यस्य सः विशुद्धस्वत्वः इत्यर्थः। सः परिशुद्धमनाः भवति इत्यर्थः। अस्य मनसः परिशुद्धिः अस्ति इत्यर्थः। पुनः निर्जनदेशे सः रमते, सः जनरहितदेशाय स्निह्यते। जनबाहुल्यदेशं परित्यज्य त्यक्त्वा सः स्वयं जनः जनरहितदेशे निवसति। अत्र श्लोकेऽस्मिन् सुयोगः अस्ति। सः एकाकी भूत्वा एव अस्य तपश्चर्यार्थम् अथवा योगविषये सः अस्य आसक्तिः अस्ति। अतः एव विजनदेशे स्थित्वा स्वजीवितं नेतुं सः सन्तुष्टः भवति इति श्लोकस्य सारांशः। धन्यवादः।